व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यमिति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं स्वरूपाणाम् एकशेष एकविभक्त इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने स्वरभिन्नानां यस्योत्तरस्वरविधिः इति सूत्रविषये इति वार्तिकविषये विचारः सञ्जातः। तत्र स्वरभिन्नानां यस्य उत्तरः इति अत्र भवति। तो स्वरभिन्नानां यस्योत्तरः अर्थात् स्वरेण भिन्नानां तत्र यस्य उत्तरः सः तत्र एक तस्य एक शेषः भवति। स्वरविधिः तस्य एक शेषः वक्तव्यः। कथम अक्षश्च अक्षस्य अक्षौ मीमांसकश्च मीमांसकश्च मीमांसकौ। यथा पूर्वदिने उक्तम् आसीत् तत्र देवनाक्षवाची यः अक्षशब्दः सः स्वप्रत्ययन्तत्वात् अन्तोदात्तः वर्तते। अपरः यः अक्षशब्दः सः घयन्तत्वात् इत्यादि सूत्रेण आद्युदात्तः। अत्र यः आद्युदात्तः तस्य एकशेषः भवति। एवं मीमांसक इत्यत्रापि एकः मीमांसक शब्दः डबल प्रत्ययान्तः तेन लिति च इति सूत्रेण सः मध्योदात्तः भवति। अपरः मीमांसक शब्दः मीमांसकं मीमांसाम् अधीते इति विग्रहे अत्र क्रमादिभ्यो गुण इति सूत्रेण अत्र गुण प्रत्यय कृते सति यह मीमांसक शब्दः निष्पद्यते। सः इत्यादि सूत्रेण आद्युदात्तः भवति। तस्य एकशेषः भवति। तात्पर्यमिदमस्ति यत्र यः आद्युदात्तः तस्य शेषः भवति, यस्य अन्तोदात्तः तस्य लोपः भवति। अक्षश्च अक्षस्य इति अक्षौ मीमांसकश्च मीमांसकः मीमांसकौ। तो स्वरभिन्नानां यस्योत्तरः स्वरविधिः यस्योत्तरः अर्थात् यः पश्चाद्वर्ती वर्तते। पश्चाद्वर्ती भवति तत्र आद्युदात्तः, पूर्वः भवति अन्तोदात्तः, पश्चाद्वर्ती यः आद्युदात्तः तस्य शेषः भवति इति एतस्य ग्रन्थस्य तात्पर्यम्। अत्र प्रश्नः भवति अक्षेति शब्दः तस्मात् घय प्रत्ययः कथं स्यात् इत्येव प्रश्नः एतस्य विषये भवति। तस्य उत्तरं जाते जायते यत् अक्षु व्याप्तौ इति धातुः भुवादि प्रकरणे पठितः वर्तते। तस्मात् घय प्रत्यय कृते यः सिद्धाक्ष शब्दः सः आद्युदात्तः भवति। एवं अत्र एक शेष विषये विचारः सञ्जातः। यतोहि समानार्थकानां स्वरूपाणां समानार्थकानां विरूपाणां स्वरूपाणां भिन्नार्थकानां इति त्रयः पक्षाः पूर्वं कथिताः सन्ति। तेषु तत्र विचारः विहितः। अधुना स्वरूपाणां अनेकार्थकानां एक शेष विषये समाधानमिदं जातं यस्योत्तरः सरः स शिष्यते।
अधुना विचारः भवति यत् एक शब्दात् आदाय 10 सप्तम यावत् ये संख्यावाचिनः शब्दः ते तत्र संख्येवाचिनः न भवन्ति। एकः द्वौ त्रयः चत्वारः पञ्च षट् सप्त अष्ट नव 10 आदशतः संख्या इति नियमात् ये संख्यावाचिनः भवन्ति। तत्र एक शेषः भवितुमर्हति न वा इति अत्र विचारः प्रवर्तते। अतएव अत्र भाष्यकारः तस्मिन् विषये प्रश्नं विदधाति। यह कस्मान्न भवति एकश्च एकश्च द्वौ च द्वौ च। अत्रापि एकशेषः स्यात्। एकश्च एष इत्युक्ते समानार्थकत्वम् अपि वर्तते, स्वरूपत्वम् अपि वर्तते। तर्हि अत्र एकशः स्यात्। एकौ इति भवेत्, द्वौ च इति द्वौ भवेत्। अत्र एकशेषः कथं न भवति इति प्रश्नः। अत्र वस्तुतः प्रदीपकारः कथयति यदि प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानाम् इति न्यायात् अत्र एक शब्दादारभ्य 10 शब्दं यावत् ये संख्यावाचिनः शब्दाः सन्ति तेषु द्वन्द्वोऽपि न भवति अनभिधानात्। अत्र एतस्य समाधानं सम्यक्तया वदति उद्योतकारः। संख्याशब्देषु एकादिषु एक शेषम् आपादयतः अयं भावः द्विचतुःशब्दादिभ्यः अनेकार्थाभिधानं घटादिशब्देभ्यः इव न स्यात् इत्यवश्यम् एकशेषेण अनेकार्थत्वं वक्तव्यम् इत्यादि शब्दानामपि तत्प्रसंगः। अर्थात् द्विचतुःशब्दादिभ्यः अनेकार्थाः घटादिशब्देभ्यः इव न स्यात्। अतः अत्र एक शेषेण अनेकार्थत्वं वक्तव्यम् इत्यादि शब्दानामपि तत्प्रसंग इति मत्वा अत्र प्रश्नः भवति। एकश्च एकश्च इत्यत्र द्वौ च इत्यत्र एकशेषः भवति न वा इति। एतस्य समाधानं कात्यायनः पूर्वं विदधाति। संख्यायाः अर्थसम्प्रत्यया दन्यपदार्थत्वाच्चानेकशेषः। संख्यायाः अर्थसम्प्रत्ययात् एकशेषः न भवति। अर्थसम्प्रत्ययात् इत्यस्य किं तात्पर्यम्? यत्र एकः शब्दः अनेकम् अर्थम् अभिधातुं शक्नोति तदा एकशेषः भवति। यथा राम शब्दः एकत्वम् अपि अभिदधाति, द्वित्वम् अपि दधाति, बहुत्वम् अपि दधाति। अतएव रामः रामो रामः इति रूपेण इति स्वरूपं तस्य भवति। तेन द्वयोः रामयोः कथनप्रसंगे रामस्य रामस्य इति रामो इति भवति। बहुनां कथनप्रसंगे रामस्य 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 इति रामः इति भवति। अत्र एक शब्दः केवलम् एकत्वम् अर्थम् अभिधातुमेव समर्थः भवति। द्वित्वस्य बहुत्वस्य अभिधाने तस्य सामर्थ्यं नास्ति। एवमेव द्वौ शब्दः केवलं द्वित्वार्थम् अभिधातुं शक्नोति, एकत्वं बहुत्वं विधातुं न शक्नोति। एवमेव तत्र त्रिशब्दः केवलं त्रित्वं बहुत्वम् अर्थमेव वक्तुं शक्नोति। तत्र एकत्वं द्वित्वं तत्र विधातुं न शक्नोति। फलतः अत्र एकशेषः न भवति। अतएव तेषां तादृशः प्रयोगोऽपि न दृश्यते। यदा प्रयोगः नास्ति तदा तेषां तत्र व्युत्पत्तिरपि न कार्यम्।
यतो हि प्रयुक्तानाम् अन्वाख्यानो न प्रयुक्तानाम् इति न्यायः वर्तते। चेदुच्यते एकौ इत्येव प्रयोगः दृश्यते कदाचित्। तत्र तु एक शेषः भवितुमर्हति। क्व भवति एकौ इति प्रयोगः? तत्र एकौ इत्युक्ते असहायादि अर्थाः तत्र बोध्यन्ते। तत्र एकौ इति कथनेन तत्र द्वौ इत्यर्थस्य ज्ञानं न भवति किल। अत्र एके इत्यपि कथ्यते, एके इत्येके इत्यपि प्रयोगः प्राप्यते। अत्र एके इत्यपि तथैव असहाय विषये एव इत्येके वदन्ति। इत्येके इत्यस्य बहुत्र प्रयोगः दृश्यते। अत्रापि एक शब्दः अत्र बहुत्व विषय कथं प्रयुक्तः वर्तते। तत्र अत्रापि एक इत्यत्र संख्यावाची शब्दः तत्र बहुत्वस्य अभिधानो न भवति। तत्र एक इति एके इत्यस्यापि कथनं यत्र भवति तत्रापि तत्र प्रसिद्धाः जनाः कथयन्ति इति इत्येके इत्यशब्दस्य अर्थः भवति प्रसिद्ध। तत्र एक शब्दः प्रसिद्धवाची वर्तते। तत्र इत्येके प्रसिद्धाः विद्वांसः इत्थं कथयन्ति। अन्यथा इति एके अनेके जनाः इत्थं कथयन्ति इत्यर्थः न भवति। एवमेव अतः एकशेषः तत्र न। एकौ इत्यत्र यत्र असहायत्यर्थते यथा प्रसिद्ध विद्वांस तत्र जनानां विषयतः एके इत्यस्य प्रयोगः भवति तत्र संख्यावाची अर्थात् तस्य नास्ति। अर्थात् अनेन तत्र त्रयः कथयन्ति इति अर्थः न भवति। अतएव तत्र एकशेषः न भवति। अपरः अपि तत्र अन्यपदार्थत्वात् अन्यपदार्थस्य संख्याः एक शेषो न भवति। अन्यपदार्थत्वात् यस्य किं तात्पर्यम्? अर्थात असंदिग्धेन पदांतरेण अयम अर्थः यदा भवति। अन्य पदार्थत्वात् अर्थात तत्र एते शब्दाः तत्र अन्य पदार्थं कथयन्ति। अन्य पदार्थम् अर्थात संख्येय विषये तेषां तत्र विशेषणत्वेन तस्य स्थितिर्भवति। एते सर्वे शब्दाः विशेषणवाचनाः। यतः पंच जनाः अत्र पंच इति शब्दे पंच संख्याकाः जनाः इत्यर्थः भवति। अतः अन्यस्य कथनं कथयन्ति स्वकीयं तेषाम् असंदिग्धः स्वकीयः पदार्थः तादृशः नास्ति येन संख्या व्यतिरिक्तः तत्र अर्थात् तत्र विशेष्यत्वेन विधायिनः इति न भवति इति कृत्वा विशेषणत्वात् विशेषणवाचिनः शब्दाः विशेषम् अभिदधत् इति कृत्वा अन्य पदार्थत्वात् इति कथनं भवति इति समाधानं दत्तम्। अत्र पूर्वपक्षी एतस्मिन् विषये शङ्कते नेतवुस्तः परिहारो अर्थात् संख्यायाः अर्थासंप्रत्ययात् अत्र एकशेषः नास्ति। अन्य पदार्थत्वात् च अत्र एकशेषः नास्ति इति यत् कथनं वर्तते तत् शोभनं नास्ति। यतो हि तादृशी प्रतीतिर्न भवति। एकश्च एकश्च इति द्वौ इति भवति। एकश्च एकश्च इति एकौ इति न भवति। द्वौ च द्वौ च इति चत्वारः भवति, न हि द्वौ इति भवति इति समाधानेन यदुक्तं तत्र एकशेषः न भवितुमर्हति तन्नोचितं। कथं? यत्तावदुच्यते संख्यायाः अर्थ असंप्रत्ययात्। संख्यायाः अर्थ असंप्रत्ययात् इति यत् कथनं वर्तते भवतः तत्र शोभनं नास्ति। अर्थासंप्रत्ययेऽपि हि सति एकशेषः भवति। यथा अर्थस्य यत्र असंप्रत्ययः नास्ति तत्रापि
तत्र एक शेषः दृश्यते। यथा गार्ग्यश्च गार्ग्यायणश्च इति गार्ग्यम्, अत्र एक शेषः भवति दृश्यते। तथा कथं भवान् वदति यत् अर्थात् सम्प्रत्ययात् एक शेषः न भवति? तदा उच्यते अत्र तु एक शेषः गार्ग्यश्च गार्ग्यायणश्च इत्यत्र स्वरूपाणाम् एक से विभक्ति सूत्रेण न भवति, अति वृद्धो यूना इत्यादि सूत्रेण अत्र भवति। ननु चोच्यते वृद्ध युवानाभिति भवति चैकशेषः। अतः तत्र भवति यदप्युच्यते अन्यपदार्थत्वाच्च तदपि शोभनं नास्ति। अन्य पदार्थेपि एक शेषः भवति। यथा विंशति इति शब्दः, विंशतिश्च विंशतिश्च इति विंशति इति एक शेषः भवति। अत्र विंशति शब्दः अपि तत्र विशेषणवाचित्वात् अन्यपदार्थकः भवति इति कृत्वा अत्रापि एक शेषः न स्यात्, किन्तु एक शेषः दृश्यते। तत्र तस्य 40 इत्यर्थः भवति, किन्तु एक शेषस्तु भवत्येव। एतस्य विषये उत्तरपक्षी वदति एवं तर्हि नेमौ पृथक् परिहारो, अर्थात् संख्यायाः अर्थात् सम्प्रत्ययात् इति एकः परिहारः, अन्य पदार्थत्वाच्च इति अपरः परिहारः इति कृत्वा अत्र एक शेषः न भवति इति कथनस्य अयम् आशयः नास्ति यत् संख्यावाचिनाम् एतेषाम् एकादि दशान्तानां शब्दानां तत्र अर्थः सम्प्रत्ययात् अथ च अन्य पदार्थत्वाच्च एक शेषः न भवति, अपितु अयं हेतुः एकः एव भवति। एवं तर्हि नेमौ पृथक् परिहारो, एक परिहारो एकः एव परिहारः भवति संख्यायार्थः सम्प्रत्ययात् अन्य पदार्थत्वाच्च इति। यत्र हि अर्थः सम्प्रत्ययः एव वा अन्य पदार्थतैव वा भवत् तत्र एक शेषः। यत्र अर्थस्य असम्प्रत्ययः अन्य पदार्थतः वा तत्र एक शेषः भवति। यथा गार्ग्यो इति भवति, विंशति इति भवति। अत्र अर्थः सम्प्रत्यये सति अन्य पदार्थत्वात् इति हेतु अत्र भवति। अत्र वाचक शब्दांतर सत्ता विशिष्टार्था सम्प्रत्ययेन तत्र एकाद्यशतां तत्र एक शेषाभावः। यत्र अर्थः सम्प्रत्यय एव वर्तते अथवा अन्य पदार्थतैव वर्तते तत्र तु भवति, किन्तु यत्र अर्थः सम्प्रत्यये सति अन्य पदार्थत्वं तत्र सहैव भवति, तत्र एक शेषः न भवति। तत्र एकादि तत्र दशान्तानां शब्दानां तत्र स्थितिः तथैव वर्तते। अर्थात् अर्थः सम्प्रत्यये सति अन्य पदार्थत्वं तेषु वर्तते इति कृत्वा तत्र एक शेषो न भवति इति समाधानम् उक्तम्। इति एकः पक्षः। अपरो पक्षः अत्र विचार्यते। अथवा नेमे एक शेष शब्दः, अथवा एकः द्वौ इत्यादि ये शब्दाः अत्र सिद्धाः भवन्ति। एकः द्वौ त्रयः चत्वारः पञ्च, अत्र एते सर्वेपि शब्दाः एवं भूताः ये सन्ति तत्र एक शेष विषयः इति सन्त्येव नहि। कथं तत्र तथा नास्ति। एते अत्र एक शेषः कथं न भवति? यतोहि तत्र एक शब्दः एकत्व संख्या विधायी भवति प्रकृत्यैव, एवं द्विशब्दः द्वित्व संख्या विधायी भवति प्रकृत्यैव, त्रिशब्दः
त्रिसंख्याभिधायी, चतुर्शब्दः चतुस्संख्याभिधायी एवं एते सर्वे शब्दाः तत्तत्संख्या वाचिन एव भवन्ति। तत् प्रत्यर्थं शब्दाभिनिवेश इति कृत्वा तेषां तस्मिन्नेव अर्थे शक्तिर्वर्तते। अतएव तत्र तेन शब्देन तस्यैव अर्थस्य प्रतीतेः सत्त्वात् तत्र एकशेषस्य आवश्यकता न भवति, यथा रामादि शब्देषु वर्तते। राम शब्दः एकत्व द्वित्व बहुत्व सर्वेषां वाचकः भवति। एकत्व विवक्षायाम् एकस्य राम शब्दस्य प्रवृत्ति, द्वित्व विवक्षायां द्वयोः राम शब्दयोः प्रवृत्ति, तृत्व विवक्षायां बहुत्व विवक्षायां वा तत्र त्रयाणां चतुर्णां पञ्चानां वा राम शब्दानां प्रवृत्तिः भवति। तत्र स्वरूपाणाम् एक विभक्तौ तत्र एकः शेष्यते, अन्ये लुप्यन्ते इति स्थितिर्भवति। सा स्थितिः अत्र नास्ति इति कृत्वा अत्र एकशेषविषयाः इति न भवन्ति इति एतेषां समाधानं भवितुमर्हति। अत्र पुनः विचारः भवति, यदि तर्हि नेमे एक शेष शब्दाः समुदाय शब्दात् तर्हि भवन्ति। अत्र स्थितिर् भिन्ना भिन्ना भवति। केचन शब्दाः एकस्यैव अर्थस्य वाचकाः भवन्ति, केचन शब्दाः समुदायस्य वाचकाः भवन्ति। यदा एकः द्वौ त्रयः चत्वारः इत्यादि शब्दाः तत्र अत्र एकशेष शब्दाः न भवन्ति, तर्हि समुदाय शब्दाः भवन्तु न। चेत् समुदाय शब्दाः भवन्ति तर्हि कः दोषः, तत्र को दोषः? तत्र उच्यते एकवचनं प्राप्नोति। समुदाय एकवचनं भवति, यते समुदायः एकः एव भवति। द्वयो वा समुदायो भवतु, त्रयाणां वा समुदायो भवतु, चतुर्णां वा समुदायो भवतु, पञ्चानां वा भवतु, अनेकेषां वा भवतु, समुदायस्तु एकः। तो तत्र एकवचनं प्राप्नोति। एकार्थाः हि समुदायाः भवन्ति, यूथं शतं वनम् एवं रूपेण तेषां तादृशः प्रयोगः प्राप्नोति। कारणमित्थमस्ति, यदा प्रत्येकं शब्दः तस्य तस्य अर्थवाचकः भवति, तदा द्वित्वविवक्षायां शब्दद्वयस्य प्रयोगापत्तिः, बहुत्वविवक्षायां बहुशब्दप्रयोगापत्तिः तत्र एकशेषः भवति। यत्र च समुदायवाचित्वं द्व्यादीनां स्वीक्रियते, तदा यूथं शतं वनम् इत्यादिवत् तत्र एकवचन प्रसंगः भवत्येव। किन्तु तत्रापि इत्थं दृश्यते, वनानि शतानि यूथानि इत्येव बहुवचनस्य प्रवृत्तिर्भवति। तत्र कारणम् इत्थम् अभवति, यत् यदा समुदाय प्रचय विवक्षा भवति तदा अयोभेद विवक्षायां तत्र बहुवचनम् अत्र वनानि इत्येव भवति, अनेकानि वनानि। अर्थात यूथान् तत्र समुदायानां बहुत्वं यत्र विवक्षते इत्यर्थः। यदा अनेकं शतं यत्र वर्तते तदा शतानि इति, यदा अनेकं वनं तदा वनानि इति, यदा अनेकं यूथं तत्र यूथानि इति। एवं रूपेण तादृशः प्रयोगः भवति। समुदायेऽपि भेदविवक्षा, प्रकारविवक्षायाम् इति। अतः अत्र चेत् एकशेषः एतेषु नास्ति तर्हि समुदायवाचिनः एते भवन्तु नाम इति आक्षेपः। एतस्मिन् विषये उच्यते सन्तु तर्हि एकशेषशब्दाः। बहुतूनां तत्र एकशेषः स्वीक्रियते, यतो हि एते सर्वे शब्दाः तदा समुदायवाचिनः तु न सन्ति। यदा समुदायवाचिनः न सन्ति तदा प्रत्येकं वाचिनः भवन्ति। प्रत्येकं वाचिनः भवन्ति चेत् तर्हि एकशेषप्रसङ्गः भवत्येव। प्रत्यर्थं शब्दनिवेशस्य जागरूकत्वात् नियमस्य
सन्तु तर्हि एक शेष शब्द है किं कृतं सारूप्यम अत्र सारूप्यम कथम स्यात् तत्र उक्तम अन्योन्य कृतं सारूप्यम अन्योन्य कृतं सारूप्यम इति शब्दस्य किं तात्पर्यम् परस्परापेक्षया द्युत्तोत्पत्तौ सत्यां तत्र प्रक्रिया वाक्यम इदं भवति द्वौ च इति द्वौ तत्र एकः द्विशब्दः शिष्यते अन्यः लुप्यते सन्ति पुनः केचित् अन्येपि शब्दाः येषाम् अन्योन्यकृतो भवति इति प्रश्नः अन्येपि एवं भूताः शब्दाः वर्तन्ते यत्र अन्योन्यकृतं तत्र भावः भवति तादृशः प्रवृत्तिनिमित्तता तेषां दृश्यते वा उच्यते सन्ति यथा माता पिता भ्राता एते शब्दाः सन्ति कथं भवन्ति एते शब्दाः अन्योन्यकृताः अन्योन्यकृतो भावः एतेषां कथं भवति यदा काचन स्त्री यदा तस्य पुत्रस्य जन्म भवति तो पुत्र जन्मनः प्राक् तस्य माता इति संज्ञा न भवति पुत्रस्य जन्मनः अनन्तरमेव स मातृव्यपदेशं लभते एवमेव संख्येन्तरापेक्षायां सत्यामेव तत्र पूर्वम् अप्रवृत्तः द्विशब्दः पश्चात् प्रवर्तते यदा संख्येयत्वेन द्रव्यद्वयं भवति तदा तद्दृष्ट्वा अत्र द्वौ इति प्रयोगः यथा पुत्रस्य जन्मसत्त्वात् अत्र माता इति व्यवहारः पिता इति व्यवहारः तत्र एकस्य पुत्रस्य अनन्तरं यदा द्वितीयः पुत्रः जन्यते उत्पद्यते तदा पूर्वस्य भ्रातुरित्यपि भ्राता इत्यपि संज्ञा भवति ततः प्राक् तस्य भ्रातृ संज्ञा न भवति एवमेव अत्रापि बोध्यम् एतस्मिन् दृष्टान्त विषये भाष्यकारः प्रतिपादयति विषमः उपन्यासः विषमः उपन्यासः इत्युक्ते दृष्टान्तद्राष्टान्तिकयोः सादृश्यं नास्ति कथं सादृश्यं नास्ति यथा पुत्रस्य जन्मनः अनन्तरं यद्यपि स्त्रियः माता इति संज्ञा पुरुषस्य पिता इति संज्ञा भवति दौर्भाग्यात् कदाचित् पुत्रस्य नष्टेपि सा संज्ञा न हीयते तत्र मातृत्व व्यवहारः पितृत्व व्यवहारः नष्टस्य पुत्रस्य विषयम् आदाय भवितुम् अर्हति एव किन्तु अत्र न अत्र संख्येयस्य अभावात् द्वादिशब्दानां प्रयोगः न भवति अतः अत्र दृष्टान्त दार्शनिकयोः अत्र भेदः भवति भाष्यकारः तथैव प्रतिपादयति सकृदेते शब्दाः प्रवृत्ताः अपायेष्वपि वर्तन्ते यदा एकवारम् एते शब्दाः प्रवृत्ताः भवन्ति यन्निरूपित पितृत्वं मातृत्वं वा वर्तते तस्य हेतोः नष्टेपि तत्र तेषां शब्दानां प्रयोगः भवत्येव तथैव उपस्थितस्य संख्येयस्य अत्र यथा द्वौ इति व्यवहारः त्रयः इति व्यवहारः भवति
तदा तत्र संख्येयस्य अभावे सव्यवहारः नोत्पद्यते इति दृश्यते। अतः अत्र भेदः। यह पुनः एकेनापि अपाये न भवति चत्वारः। यदा तत्र त्रयः वर्तन्ते, चत्वारः वर्तन्ते, तस्य एकस्य अपायः भवति चेत् तर्हि त्रयः इत्येव व्यवहारः भवति, चत्वारः इति व्यवहारः न भवति। अतः अत्र भेदः। तेन रूपेण तथा व्यवहारः न कर्तुं शक्यते। तस्य विषये तत्र दृष्टान्त वैषम्य परिहार विषये भाष्यकारः वदति, अन्यत् इदानीम् इदम् उच्यते सगृदेते शब्दाः प्रवृत्ता अपायेषु वर्तन्ते, यत्तु भवान् अस्मांश्चोदयति सन्ति पुनः केचित् अन्येऽपि शब्दाः येषाम् अन्योन्यकृतो भावः भवति इति। तत्र एते अस्माभिः उपन्यस्ताः, तत्र एतद् भवान् आह सकृते शब्दाः प्रवृत्ता अपायेषु वर्तन्ते इति एतच्च वार्तम्। अर्थात अन्यत् इदानीम् एतदुच्यते। अर्थात भवतः यत् कथनं वर्तते, भवतः कथितं यत् अन्योन्यकृतो भावः भवति, अत्र एकादि शब्देषु अन्योन्यकृतः भावः नास्ति, तत्र एकशेषः न, तत्र अन्योन्यकृतं सारूप्यम् अत्र वर्तते। तत्र प्रश्नः भवति, क्वचित् अन्योन्यकृतो भावः वर्तते वा, सारूप्यं भवति वा? तत्रोक्तं यत् माता पिता भ्राता इत्यत्र भवति। तो भवता कथितं सकृदेते शब्दाः प्रवृत्ता अपायेषु वर्तन्ते, तथा तत्र एकादि शब्द विषये नास्ति। तो यत्तु भवान् अस्मांश्च चोदयति सन्ति पुनः केचित् अन्येऽपि शब्दाः येषाम् अन्यकृतो भावः भवति, तत्रोक्तं तत्र एते अस्माभिः उपन्यस्ताः मातृ इत्यादि शब्दाः। तत्स्मिन् विषये भवतः कथनं वर्तते सकृदेते शब्दाः प्रवृत्ताः अपायेषु वर्तन्ते, किन्तु तथा एकादि शब्देषु नास्ति इति भवतः यत् कथनं, तत्र एवं वक्तुं शक्यते। किं वक्तुं शक्यते? एकैको नोद्यन्तुं भारं शक्नोति यत् कथं तत्र एकैकः कर्ता स्यात् सर्वे वा स्युः कथं युक्तं कारणम् उद्यमनं चेन् नोद्यच्छति चान्तरेण तत्तुल्यं तस्मात् पृथक् पृथक् ते कर्तारः सव्यपेक्षास्तु। एकैकः भारम उद्यन्तुं न शक्नोति। यदा कश्चन एवं भूतः भारः यत् एकः जनः एव तस्य भारं वोढुं समर्थः न भवति, तथैव कस्यचित् कार्यविधाने एकैकः कर्ता न भवति, फलतः तत्र अनेकेषां संयोजनं क्रियते। सर्वे वा स्युः तत् कथं युक्तं, तत्र सर्वे तत्र भवन्ति। एवं कारणम् उद्यमनं चेत् नोद्यच्छति चान्तरेण तत्तुल्यम्। एवमेव अत्र स्वतुल्य द्वितीयं सहायं विना उद्यमनं न भवितुमर्हति, तथा दृश्यते। तस्मात् परस्परासापेक्षं पृथक् पृथक् कर्तृत्वं भवति सर्वेषां तेषां। कारणम् उद्यमनं चेत् नोद्यच्छति चान्तरेण तत्तुल्यं तस्मात् पृथक् पृथक् ते कर्तारः सव्यपेक्षास्तु। अर्थात् तत्र व्यपेक्षायां सव्यपेक्षास्तु तत्र उक्तं वर्तते। सव्यपेक्षास्तु इत्यस्य किं तात्पर्यम्? अर्थात वस्तुतः द्व्यादीनाम् एक से शब्द अभावे नियमतः उद्भूता वयोभेद समुदाय विवक्षा तत्र सर्वत्र भवति। तत्र यदा उद्भूता वयोभेद समुदाय विवक्षा भवति
तत्र न कदाचिदपि द्व्यादि शब्देभ्यः तत्र एकवचनं संभवति। अतएव तेभ्यः एकादि शब्देभ्यः अत्र एकशेषः न जायते इति समाधानं कथितं वर्तते। अर्थात् तत्र उद्भूतावयवेद विवक्षायां तत्र द्विवचनं बहुवचनं या द्वित्वं द्विशब्दस्य प्रयोगः बहुशब्दस्य त्रिशब्दस्य चतुष्शब्दस्य वा प्रयोगः भवति। अनुद्भूत भेद विवक्षायां तत्र एकवचनं भवति। अनुद्भूत भेद विवक्षा केवलं एक शब्दे भवति। अतः एक शब्दः नित्यम् एकवचनान्तः। तत्र अत्र उभयावयव भेद तत् भेद विवक्षायां तदा द्वौ इति व्यवहारः। तत्र अनेकावयव भेद विवक्षायां तत्र त्रयः चत्वारः पञ्च षट् इत्यादि शब्दानां तत्र प्रयोगः भवति। एवं रीत्या अत्र एकशेषस्य आपत्तिर्न भवति इति समाधानम् उक्तं भगवता भाष्यकारेण। अपरोऽपि एकः विचारः आयाति। प्रथम मध्यमोत्तमानाम् एकशेषः असरूपत्वात्। प्रथम मध्यमोत्तमानाम् एकशेषो वक्तव्यः। पचति च पचसि च पचतः पचसि च पचामि च पचावः पचति च पचसि च पचामि च इति पचामः। अत्र एकशेषः वक्तव्यः। प्रश्नः भवति अत्र एकशेषः कथं न भवति, किं पुनः कारणं न सिद्ध्यति? तदा उच्यते स्वरूपाणाम् एकशेषः। अत्र तु समानरूपत्वं नास्ति। तस्मात् धेतोः अत्र एकशेषः तत्र एकशेषः न भवितुमर्हति इति कृत्वा अत्र एकशेषः करणीयः। अत्र कैयटः सम्यक् विचारयति यत् अयं प्रसंगः कथं समागतः, कं भावमादाय अत्र प्रथम मध्यमोत्तमानाम् एकशेषो असरूपत्वात् इति विचारः समागतः। कैयटः प्रतिपादयति एकस्मिन् पुरुषे क्रियायाः एकत्वात् नास्ति एकशेषः। एकस्मिन् पुरुषे यदा प्रथम पुरुषमादाय तत्र पचति पचतः पचन्ति, तत्र क्रिया एकैव वर्तते। कर्तृभेदः पाकक्रिया कर्ता तत्र देवदत्ता भवति, देवदत्तौ भवतः देवदत्ता भवन्ति इति कृत्वा तत्र एकत्वं द्वित्वं बहुत्वं भवति कर्तृभेदात् इति विषये पूर्वं सम्पादितम्। अतः अत्र तत्र एकशेषः न भवति। पुरुषभेदेन तु तत्र प्रत्यक्त पराक्तादि भेदे विरोधात्, प्रत्यक्त पराक्त भेदे विरोधात् क्रियायाः अनेकत्वात्। तो प्रत्यक्त्व पराक्त्व इत्यस्य किं तात्पर्यम्? अर्थात् अत्र प्रत्यक्त्व इत्यस्य तात्पर्यं भवति अहंकारानास्पद चैतन्यम्। अहंकारास्पद चैतन्यम्, अहंकारास्पद चैतन्यं भवति प्रत्यक्त्वम् अर्थात् युष्मत् शब्दः। पराक्त्वं भवति अहंकारास्पद चैतन्यत्वम्। अत्र प्रत्यक्त्व पराक्त्व भेदे अत्र विरोधः भवति। फलतः तन्निरूपित क्रियाणां तत्र भेदः भवति। तो क्रियाणां भेदस्य सत्त्वात्
तत्र एक शेषा भवितुम् अर्हति। यतोहि तत्र प्रथम पुरुषे केवलं चेतनत्वमात्रम्, चेतनावान् पुरुषः। युष्मदि शब्द प्रयोगे अहंकारानास्पद चेतन कर्ता भवति, तदृष्ट्या सह भिन्नः। अहम अस्मदि शब्द प्रयोगे अहंकारास्पद चेतनत्वं तद विशिष्टः कर्ता भवति। तो एवं तत्र भिन्न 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 कर्तॄणां तत्र स्थिते सत्वात् तन्निरूपित क्रियापि भिन्ना भवति इति कृत्वा तत्र भिन्न पुरुषाणाम् एक शेषः भवितुमर्हति। क्रियाभेदात् एकस्मिन् पुरुषे न भवितुमर्हति क्रियायाः एकत्वात् इति तात्पर्यम्। यदा च युष्मदस्मदि एव अनेकार्थाभिधान समर्थे तदा तत्र अयं विचारः। अत्रापि च निमित्तभेदायाः एव क्रियायाः आख्यातेन अभिधानं यत्र भवति, यदा अत्रापि निवृत्तभेदाय एव क्रियायाः आख्यातेन अभिधानं भवति तदा तत्रापि एक शेषः अनुभवतुमर्हति इति तात्पर्यम्। इत्थम् एक शेष विषये पंचपक्षाः पूर्वं स्थापिताः, अनन्तरं तत्र षष्ठोऽपि पक्षः श्रावितः। तत्र त्रिषु पक्षेषु एक शेषः भवितुमर्हति इति समाधानं जातम्। अनन्तरं विचारः सञ्जातः ये संख्यावाचिनः शब्दाः आदर्शतः संख्या संख्ये इत्यत्र एक शब्दादारभ्य 10 शब्दं यावत् एतेषाम् एक शेषः भवितुमर्हति वा न वा भवितुमर्हति तस्मिन् विषयेपि समाधानं जातम्। एवं प्रथम मध्यमोत्तमानाम् एक शेषः भवितुमर्हति न वा एतस्मिन् विषयेपि समाधानं जातम्। अत्र समाधानं जातम् असरूपत्वात् तत्र एक शेषः न भवितुमर्हति। अनन्तरं विचारः भवति एतत् सूत्रम् एक शेष विधान आवश्यकमस्ति वा न वा। एतत् सूत्रं विनापि कार्यं भवितुमर्हति वा न वा। अर्थात् एतत् सूत्रस्य प्रत्याख्यान पक्षोऽपि कश्चन विचारितो वर्तते भगवता भाष्यकारेण, तस्मिन् विषये किञ्चित् उच्यते। द्विवचन बहुवचना प्रसिद्धि एकार्थत्वात्। द्विवचन बहुवचनयोश्च अप्रसिद्धि किं कारणम् एकार्थत्वात् एकोऽयम् अवशिष्यते तेन अनेन तदर्थेन भवितव्यं किम अर्थेन यदर्थः एकः किमर्थश्चैकः एकार्थः। अत्र यथा रामश्च रामस्य इति रामौ अथवा रामश्च रामस्य रामस्य इति रामः, अत्र एकः शब्दः शिष्यते। प्रत्यर्थं शब्दनिवेशः इति कृत्वा यदा एक शब्दः शिष्यते तदा एकस्यैव अर्थस्य विधायकः स्यात्। तदा द्विवचन बहुवचनयोः अप्रसिद्धिर्भवेत्। यतोहि सः अवशिष्टः शब्दः एकार्थकः भवेत्। एकः अयम् अवशिष्यते तेन अनेन तदर्थेन भवितव्यम्। एकर्थस्य वाचकः स्यात्, अनेकर्थस्य वाचकः न स्यात्। तस्य यः अदर्थः एकः किमर्थश्चैकः एकार्थः। एतस्मिन् विषये कैयटः एतस्य भाष्यस्य भावं प्रदर्शयति। कथयति प्रत्यर्थम शब्दनिवेशे एकैकः शब्दः एकार्थाभिधायी इति सह विवक्षायां निवृत्तेषु शब्दान्तरेषु शिष्यमाणेन शब्देन
स्वस्मिन्नेव एकत्रार्थे अवस्थेयम् इति भावः सर्वेषु पक्षेषु अयं दोषः प्रातिपदिकैकशेषे द्विवचन बहुवचनानाम् अनुत्पत्ति प्रसंगः विभक्त्यन्तानां विभक्तौ वा परतः एकशेषे च अर्थाभावात् द्विवचन बहुवचन निवृत्ति प्रसंग अतः स्वभावतः शिष्यमाणः अनेकार्थः किम एकशेषेण एकशेषेण सह अनेकार्थः कथं भवति इति प्रश्नः। उच्यते नैकार्थ्यम् नयम् एकार्थः किं तर्हि द्व्यर्थः बहुर्थश्च यः शिष्यमाणः शब्दः स एकार्थः न भवति द्व्यर्थोऽपि भवति बहुर्थोऽपि भवति। नैकार्थमिति चेत् आरम्भानर्थक्यं चेत् शिष्यमाणः शब्दः एकार्थ्यं न भवेत् तर्हि एक शेषारम्भः एव अनर्थकः स्यात्। इह शब्दस्य स्वाभाविकी वा अनेकार्थता वा वाचनिकी वा न एकार्थमिति चेत् एक शेषारम्भः अनर्थकः स्यात्। चेत् सा एकार्थकः न स्यात् तर्हि सः अत्र एक शेष कथनमेव तत्र अनर्थकः स्यात्। कथं इह शब्द स्वाभाविकी वा अनेकार्थता कथम अनेकार्था स्वाभाविकी वर्तते अथवा वाचनिकी वा वर्तते। यद्यपि सर्वमेव स्वाभाविकं तथापि यत्र प्रयोग विप्रयोगो दृश्यते तत्र प्रयोग निवारणाय यदुच्यते तद वाचनिकम् अवधीयते। अत्र स्वभावतः द्वित्वविवक्षायां द्विवचनस्य प्रयोगः बहुत्वविवक्षायां बहुवचनस्य प्रयोगः तदर्थम् एकशेषसूत्रस्य आवश्यकता एव नास्ति। शब्दार्थ संबंध से नित्यत्वं तत्र शब्दार्थ संबंध से नित्यत्वं यदा वर्तते तदा द्वित्वविवक्षायां तत्र द्वयोः अर्थयोः बोधनाय तत्र शक्ति द्विवचनस्य शब्दस्य शक्तिर्भवति। एवं बहुत्वविवक्षायां बहूनां बोधे तत्र बहुवचनस्य शब्दस्य तादृशस्य तत्र शक्तिर्भवति तादृशसम्बन्धः भवति स च नित्यः। तदर्थं स्वरूपाणवेशे विभक्ति सूत्रस्य आवश्यकता नास्ति। एवं स्थितिरस्ति अतः एतत् सूत्रम् अनावश्यकमस्ति। तद् यदि तावत् स्वाभाविकी एतस्मिन् विषये यदा स्वाभाविकी प्रवृत्तिः वर्तते अशिष्यः एकशेषः एकेन उक्तत्वात् अशिष्यः एकशेषः एक शेषः अत्र आवश्यकः नास्ति। किं कारणम् एकेन उक्तत्वात् तस्यार्थस्य द्वितीयस्य प्रयोगेण च न भवितव्यम् उक्तार्थानां प्रयोगात्। यदा एकः एव कथितः शब्दः तस्य द्वित्वस्य बहुत्वस्य च बोधकः भवति प्रत्यर्थं शब्दनिवेशः इति नियमे सत्यपि जागरूके यदा एकेन शब्देन द्वित्वस्य बहुत्वस्य प्रतीतिर्भवतुम् अर्हति तदा अपरस्य शब्दस्य प्रयोगस्य आपत्तिरेव न भवति। यदा एकः एव शब्दः कथयति अपरस्य शब्दस्य प्रयोगस्य आपत्तिर्न भवति तदा एकशेषस्यापि आवश्यकता न भवति। अर्थात् द्वयोः रामार्थयोः कथनार्थं तत्र रामस्य द्वयोः रामशब्दयोः प्रयोगस्य आवश्यकता न भवति। एकः एव रामशब्दः द्वितीयविवक्षायां तत्र रामद्वयं कथयति एवमेव रामत्रयं कथयति तस्मिन् तस्य शक्तेः सत्त्वात्। अतः अत्र एकशेषः अशिष्यः एकेन उक्तत्वात् तस्यार्थः तृतीयस्य प्रयोगेण न भवितव्यम् कथम् उक्तार्थानाम् प्रयोगः। यदा तेनैव शब्देन तेषाम् अर्थानां बोधः भवति चेत् पुनः तस्य बोधनाय अपरस्य शब्दस्य प्रयोगस्य आपत्तिर्न भवति। न वक्तव्यं सिद्धम् एकशेष इत्यर्थः अर्थात् एतत् न वक्तव्यम् एकशेषः तत्र आवश्यकं वर्तते। कथम् एकशेषारम्भ सामर्थ्यात् अयम् अर्थः गम्यते शिष्यमाणः
शब्दो अनेकार्थावधायीति एकेन न हि अनेकार्थावधायी धानाय एक शेषः क्रियते। एकार्थाभिधाने तु अनेक शब्दा प्रसंगात अनर्थकम एक शेषः स्यात्। तात्पर्यम् इत्थं भवति, स्वतः शब्दः तस्य अर्थस्य अभिधायकः न भवति यावत् केनापि शास्त्र विशेषेण तत्र सामर्थ्यं न कल्प्यते। सामान्येन उच्चरितः शब्दः एकत्वस्य वाचकः भवति। कथं? तत्र एकत्व संख्या केवलान्वयी सर्वत्र तिष्ठति इति कृत्वा। यद्यपि आकाशम् अनन्तं वर्तते तथापि तत्र एकम् आकाशम् इति व्यवहारः भवति। वायुः सर्वत्र वर्तते तथापि एकः वायुः इति सामान्येन व्यवहारः भवति। यद्यपि तत्र 51 वायुनां स्वरूपं वर्तते, भिन्नतया वर्तते, किन्तु वायुः इति सामान्येन एकवचनतया अपि प्रवृत्तिर्भवति। वायुर्वाति, वायवः वान्ति इति प्रयोगः प्रायः न दृश्यते, वायुर्वाति इति प्रयोगः भवति। एवम् अत्रापि तत्र उच्चरितः एकः शब्दः एकस्यैव अर्थस्य प्रत्यायकः भवति। यदा तत्र द्वित्वस्य बहुत्वस्य वा प्रतीतिर्भवति, तत्र बहूनां द्वयोः प्राप्तयोः एकः शिष्यते, अन्यः लुप्यते। यः शिष्यते सा लुप्यमानार्थाभिधायी इति कृत्वा शिष्टः रामशब्दः, रामादिशब्दः तत्र अर्थद्वयम् एवं अर्थत्रयं वा कथयति। एव एतदर्थं तत्र एकशेषः आवश्यकः इति वक्तुं शक्यते। अतः अत्र एकशेषस्य आवश्यकता भवति। एको एव अवश्यते सा द्व्यर्थः बहुर्थः भवति। उच्यते न वक्तव्यं सिद्धम एकशेष इत्येव। अर्थ एकशेषारम्भ सामर्थ्यात् अयमर्थः गम्यते शिष्यमाणः शब्दः अनेकार्थाभिधायी अन्या रीत्या, अतः एकशेषः शिष्य इति न वक्तव्यः। तत्र पुनः आक्षेपः भवति, कथं पुनः एकोऽयम् अवशिष्यते इत्यनेन द्व्यर्थता बहुर्थता शक्या लब्धुम्। यदा एकः अवशिष्यते तदा द्व्यर्थस्य प्रतीतिः कथं भवति, बहुर्थस्य प्रतीतिः कथं भवति इति विषये उच्यते इति प्रश्ने। तच्च एकशेषकृतम्, अर्थात तस्य अर्थस्य प्रतीतिः एकशेषेण लभ्यते। यदा रामस्य रामस्य इति द्वित्वविवक्षां द्वयोः रामशब्दयोः सम्प्राप्तिः, तदा यः शिष्यते सः स्वस्य लुप्तस्य च उभयोः अर्थयोः वाचकः भवति। एवं यत्र त्रयाणां शब्दानां सम्प्राप्तिः रामस्य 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 इति, तत्र यः शिष्यते सः स्वस्य लुप्तयोः अपरयोश्च वाचकः स भवति। या शिष्यते सा लुप्यमानार्थाभिधायी इति रीत्या तत् एकशेषं विना न भवितुमर्हति। तच्च एकशेषकृतं नहि अन्तरेण तद्वाचिनः शब्दस्य प्रयोगं तस्यार्थस्य गतिर्भवति। पश्यामश्च पुनः अन्तरेण तद्वाचिनः शब्दस्य प्रयोगं तस्यार्थस्य गतिर्भवति। अग्निचित् सोमसुत् इत्यादि। यथा अग्निचित् अग्निं चिनोति इति अग्निचित्, सोमं सुनोति इति सोमसुत्। अग्निचयनकर्ता सोमचयनकर्ता, अत्र कर्तृर्थस्य लाभः भवति। यद्यपि यत्र क्युप् प्रत्ययः नास्ति, यः कर्तृर्थे विहितः, तथापि यः प्रकृतिमात्रम् अवशिष्टं वर्तते अग्निचित् इति सोमसुत्, स लुप्यमानस्य प्रत्ययस्य यः कर्तृर्थः
तस्यापि वाचकः भवति इति कृत्वा अग्निकर्मक चयनकर्ता सोमकर्मक सवनकर्ता इति अर्थः भवति अग्निचित् शब्दस्य सोमश्व शब्दस्य। ते मन्यामहे लोपकृतम् एतत् येन अत्र अंतरेणापि तदवाचिनः शब्दस्य प्रयोगं तस्यार्थस्य गतिर्भवति इति। तत् तस्य प्रत्ययस्य प्रयोगं विनैव यत् कर्तृर्थस्य अग्निचित् सोमसुत इत्यत्र प्रतीतिर्भवति तेन इत्थं ज्ञायते यस्य लोपः अत्र विहितः भवति तस्य प्रयोगं विनापि यः अवशिष्टः वर्तते तद्वाचिनः कर्तृवाचिनः शब्दस्य प्रयोगं विनापि तस्य कर्तृर्थस्य अत्र प्राप्तिर्भवति अवशिष्टेन शब्देन। तथैव अत्रापि रामस्य रामस्य इति एकः अवशिष्टः रामशब्दः स्वस्य यथा बोधकः भवति तस्य लुप्तस्यापि रामशब्दस्य बोधकः भवति इति रामो इति द्विवचनः शब्दः तत्र प्रयुज्यते एवमेव रामः इत्यत्रापि द्रष्टव्यम्। अतः अत्र व्यर्थता बहुवर्थः तथैव इहापि एकशेषकृतम् एतत् येन अत्र एकः अयम् अवशिष्यते तेन च द्व्यर्थतायाः बहुवर्थतायाः च प्रतीतिर्भवति। तत्शब्दस्य द्व्यर्थता बहुवर्थता सिद्ध्यति अवशिष्यस्य। अत्र पुनः विचारः भवति उच्यते उच्येत तर्हि न तु गम्येत। भवतु न वचनात् अनेकार्थ कार्याणि भवन्तु उच्चेत किंतु न तु गम्येत किंतु तादृशस्य अर्थस्य प्रतीतिर्न भवति। कथम् उच्चरितः शब्दः प्रत्ययो भवतु नानुच्चरितः यस्य अर्थ यस्य शब्दस्य तादृशम् उच्चारणं तेनैव रूपेण तस्य ज्ञानं भवति। यो हि गाम् अश्वम् इति ब्रूयात् अश्वं वा गौरिति न जातु चित संप्रत्यय। अर्थात यदा गौरित्युच्यते तदा गोः प्रतीतिः भवति। अश्व इत्युच्यते तर्हि अश्वस्य प्रतीतिर्भवति। किन्तु तत्र गौः इत्युच्यमाने अश्वस्य प्रतीतिर्न भवति। तत्र अश्वः इत्युच्यमाने गौ इत्यस्य प्रतीतिर्न भवति। अतएव अत्र यदा एकस्य राम शब्दस्य प्रयोगः भवति तर्हि एकस्यैव अर्थस्य उपस्थापकः भवति। द्वित्वस्य बहुत्वस्य उपस्थापकः न भवितुमर्हति। तेन अनेकार्थाभिधाने यत्नं कुर्वता अवश्यं लोकः पृष्ठतः अनुगन्तव्यः केषु अर्थेषु लौकिकाः कान् शब्दान् प्रयुञ्जते इति। लोके च एकस्मिन् वृक्ष इति प्रयुञ्जते द्वयोः वृक्षौ बहुषु वृक्षाः इति। यही तर्हि लोको अवश्यं शब्देषु प्रमाणं किमर्थम् एकशेषः आरभ्यते। अत्र भाष्यकारः लौकिकं प्रयोगम् आदाय एतस्य सूत्रस्य प्रत्याख्याने प्रयत्नं विदधाति। तत्र तेन अनेकार्थाभिधाने यत्नं कुरुता अवश्यं लोकः पृष्ठतो अनुगन्तव्यः। लोके जनाः कथम् अर्थद्वयाभिधाने द्विवचनस्य प्रयोगं कुर्वन्ति बहुवर्थाभिधाने तत्र शब्दस्य प्रयोगं कुर्वन्ति। यतो हि व्यवहार विषये लोकः प्रमाणं भवति। लोके यादृशं स्वरूपं वर्तते शास्त्रेऽपि तत्स्वरूपं ग्राह्यम्। अतएव भाष्यकारः कथयति तेन अनेकार्थाभिधाने यत्नं कुर्वता जनेन अवश्यं लोकः पृष्ठतः अनुगन्तव्यः। अर्थात लोकस्य अनुसरणं करणीयम्। केषु अर्थेषु लौकिकाः कान् शब्दान् प्रयुञ्जते कथं तत्र तादृशः प्रयोगः भवति। लोके कथं भवति। लोके च एकस्मिन् वृक्षः इति प्रयुज्यते। एवमेवं द्वयोः कृते वृक्षौ इति प्रयुज्यते।
बहुशकृते तत्र वृक्षा इति प्रयुज्यन्ते। तो यदि तर्हि लोकः अवश्यम शब्देषु प्रमाणं वर्तते, अर्थात एकत्व विवक्षायाम् एकवचनं द्वितीय विवक्षायां द्विवचनं बहुविवक्षायां बहुवचनं लोके प्रवृत्ति भवति, एक शेषं विनैव तत्र तेषा तादृशा शब्दाः प्रयुज्यन्ते। फलतः अत्र एकशेषस्य न काचन आवश्यकता वर्तते। शास्त्रेऽपि यथा लोके व्यवहारः तथा शास्त्रे व्यवहारः स्यात्। अपरस्य एकशेष विचारस्य प्रसंगः अनावश्यकः। एवं रूपेण एतस्य प्रात्याख्यानं प्रथमदृष्ट्या भगवान् भाष्यकारः अपि ददाति। यतो हि समयः सञ्जातः, अग्रे पुनः एतस्मिन् विषये चर्चा भविष्यति। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।